क्लेशनाशाय गोविंदाय नमो नमः। गौणश्चेन्नात्मशब्दात् ओम गोविंद भाष्यं पठामि। तत्र वाच्यत्वेन दृष्टः असौ सत्वोपादिकः न भवेत्। कुतः? आत्मशब्दात्। आत्मैव इदमग्र आसीत् पुरुषविदः इति बृहदारण्यकोपनिषदि वर्तते। इति वाजसनेयके आत्मा वा इदम् एक एव अग्र आसीत् नान्यत् किञ्चन मिषते स ईक्षत लोकान् नु सृज इत्यैतरेयके च सृष्टेः पूर्वस्य पुरुषस्य आत्मशब्देन अभिधानात् तस्य शब्दस्य पूर्णे ब्रह्मणि मुख्यवृत्तता प्राग् अभानि वदन्ति तं तत्त्वविदस्तत्त्वं यज्ञानम् अद्वयम् ब्रह्मेति परमात्मेति भगवानिति शब्दते। शुद्धे महाविभूताख्ये परे ब्रह्मणि शब्दते। मैत्रेय भगवत्शब्दः सर्वकारणकारणे इति विष्णुपुराणे इत्यादि स्मृत्या च पूर्णस्य शुद्धस्य वाच्यता न हि अवाच्यः शब्दितुं शक्यः इत्यादिकम् उक्तम्। इदानीं किम् उच्यते इति चेत् गौणश्चेत् न आत्मशब्दात् इति सूत्रम्। अर्थात् अद्वैतमते पुनः आत्मद्वयम् अङ्गीकृतं वर्तते। निर्गुणं ब्रह्म सगुणं ब्रह्म इति ब्रह्मद्वयम् अङ्गीकृतम्। निर्गुणं ब्रह्म इति यद्वर्तते तत् नित्यशुद्धबुद्धमुक्तस्वभावः इत्यादिकं तस्य उच्यते। अर्थात् तद्ब्रह्मणः पुनः निराकारः निर्गुणः निर्धर्मकः एकः शुद्धः इत्यादिकं तद्ब्रह्म अधिकृत्य उच्यते। एवञ्च गुणाभावत्वं धर्माभावत्वं आकारादिशून्यत्वं निर्गुणब्रह्मणः अङ्गीक्रियते। सगुणब्रह्म इति कः इति चेत् अयं चतुर्मुखब्रह्म हरिः कृष्णः शिवः इत्येते सर्वेपि सगुणब्रह्मपदवाच्याः। अर्थात् एते पुनः गुणविशिष्टाः सन्ति। आनन्दकल्याणादि गुणविशिष्टाः एते एव। अतः एते सगुणं ब्रह्म इति एतान् स्वीकृत्य उच्यते। अतः अत्र गौणश्चेत् न, यदि गौणः शुद्धः निरुपाधिकः ब्रह्म यदा वाच्यतां गच्छति सः तदानीं तत् सगुणब्रह्म इति उच्यते। सगुणब्रह्म इति यद्वर्तते तत् लक्षणया बोधयितुं शक्यते इति तैरेव अङ्गीकृतम्। एवञ्च वाच्यत्वं कस्य भवति इति चेत् सगुणब्रह्मणः उपनिषदैकगम्यत्वम् इति यदुक्तम् उपनिषद्वाच्यत्वं पुनः निर्गुणब्रह्मणः न किन्तु सगुणब्रह्मणः इति तेषां वादः। अतः अत्र उच्यते गौणश्चेत् न आत्मशब्दात् तदेव उच्यते। वाच्यत्वेन दृष्टः असौ सत्वोपादिकः न भवेत्। वाच्यत्वेन अर्थात् वाच्यत्वं कुत्र उच्यते अस्माभिः? आत्मैव इदमग्र आसीत् इति उक्तम्। तत्र सर्वत्रापि वाच्यत्वम् अस्माभिः कीदृशं ब्रह्म पुरस्कृत्य उक्तम् अस्माभिः इति चेत् निर्गुणब्रह्म स्वीकृत्यैव अस्माभिः तत्र वाच्यत्वम् अस्माभिः प्रतिपादितम्। न पुनः सगुणं ब्रह्म इति यद्वर्तते तत्स्वीकृत्य तत्र वाच्यत्वमिति नोक्तम्। तदेव उच्यते गौणश्चेत् न
आत्मशब्दात् इति वर्तते। तदेव च आच्यत्वेन दृष्टः असौ सत्त्वोपाधिकः न भवेत्। कुतः? आत्मशब्दात् इति उच्यते। तत्र सत्त्वगुणविशिष्टः सत्त्वोपाधिकः इति सगुणं ब्रह्म स्वीकृत्य तर्हि किमुच्यते? सत्त्वादिगुणविशिष्टो भवति इति तैः सत्त्वोपाधिकत्वं ब्रह्मणः अङ्गीक्रियते। परन्तु तत्पुनः अत्र नोक्तं। किन्तु निर्गुणं ब्रह्म इति जिज्ञास्यं ब्रह्म किम्? अथातो ब्रह्म जिज्ञासा इत्यत्र ब्रह्मणः जिज्ञास्यत्वं मुक्तं। तद्ब्रह्म कीदृशं? तत् कीदृक् ब्रह्म तत्र उक्तं? निर्गुणं ब्रह्म एव तत्र उक्तम्। अतः निर्गुणं ब्रह्म इति यद्वर्तते तदेव स्वीकरणीयं भवति। पुनः सगुणं ब्रह्म इति यद्वर्तते तस्य स्वीकारः न भवेत्। कुतः न भवति इति चेत् आत्मशब्दात्। आत्मशब्दप्रयोगः तस्मिन् ब्रह्मणि आत्मशब्दप्रयोगः सर्वत्र दृश्यते। कुत्र दृश्यते? आत्मैव इदमग्र आसीत् पुरुषविदः इति वाजसनेयके बृहदारण्यकोपनिषति वाजसेनीय शाखायां पुनः आत्मैव इदमग्र आसीत् इति तत्र उक्तम्। तस्य अर्थः कः? सृष्टेः पूर्वम् अर्थात् प्रलयकाले पुनः केवलम् आत्मैव इदमग्र आसीत्। कश्चन पुरुषः आसीत्। तस्य पुरुषस्य नामधेयं किम्? आत्मा इति। आत्मा एक एव तदानीम् आसीत् इति तत्र उक्तमस्ति। एवञ्च ऐतरेयोपनिषदि अपि एतदेव उच्यते। आत्मा वा इदमेक एव अग्र आसीत् नान्यत् किञ्चन मिषत् स ईक्षत लोकान्नुसृजा। अस्य अर्थः कः? अत्र सृष्टेः पूर्वम् आत्मा वा इदम् अग्रे इत्यस्य सृष्टिकालात् पूर्वं प्रलयकाले आत्मा वा इदम् एक एव आसीत्। केवलम् आत्मा आसीत् इत्यर्थः। एक एव आत्मा तदानीम् आसीत्। सा नान्यत् किञ्चन मिषत्। अन्यत् किञ्चित् वस्तु तदानीं नास्ति। अन्यत् किञ्चन मिषत्। मिषत् इत्यस्य प्रकाशत्वम् इत्यर्थः। प्रकाशमानं किञ्चित् वस्तु तदानीं न आसीत् इत्यर्थः। नान्यत् किञ्चन मिषत् इति वर्तते। एवञ्च प्रकाशमानं किञ्चिदपि तदानीं वस्तु नासीत्। एकः एव प्रलयकाले एकः एव आत्मा आसीत् इति उच्यते। एवञ्च तत्र किम् उक्तं? तदेव उच्यते टीकायामपि। असौ पुरुषः मिषत् इत्यस्य अर्थः कः? प्रकाशमानम् इत्यर्थः। प्राक् जन्मादिसूत्रभाष्ये स ईक्षत लोकान्नुसृजा। अर्थात् यः आत्मा प्रलयकाले वर्तते सः आत्मा एवम् अचिन्तयत्। किमिति? अहं प्रजानां सृष्टिं करोमि इति सः इच्छां कृतवान् इति वर्तते। अतः लोकान्नुसृजा इति। एवञ्च यः सृष्टेः प्राक् प्रलयकाले यः आत्मा आसीत् सः आत्मा अत्यन्तं प्रकाशवान्। तथा तदानीं नान्यत् किञ्चन मिषत्। अर्थात् प्रकाशमानं किञ्चिदपि वस्तु तदानीं न आसीत्। एवञ्च तदानीं यः आत्मा आसीत् स आत्मा एवम् इच्छां कृतवान्। किमिति? अहं लोकानां सृष्टिं करोमि इति सः इच्छां कृतवान् इति श्रुतिरेव अत्र वदति। भवतु नाम।
अनेन किं सञ्जातम् अस्माकम् इति चेत् अस्यां श्रुतौ पुनः आत्मा वा इदमेक एव अग्र आसीत् इति ब्रह्माणम् उद्दिश्य अत्र ब्रह्मणि आत्मशब्दप्रयोगः अस्माकं दृश्यते। एवञ्च जिज्ञास्यं ब्रह्म यद्वर्तते तद्ब्रह्म कीदृशं, तत् सगुणं वा निर्गुणं वा इति चेत् जिज्ञास्यं ब्रह्म यदि निर्गुणं भवति तर्हि तद्ब्रह्म स्वीकृत्यैव अत्र आत्मा वा इदमेक अग्र आसीत् इति तस्मिन्नेव निर्गुणब्रह्मणि आत्मशब्दप्रयोगः श्रूयते। एवञ्च यः प्रलयकालात् पूर्वं सृष्टिकालात् पूर्वं प्रलयकाले यः आत्मा आसीत् तदेव ब्रह्म भवति। एवञ्च तस्मिन् ब्रह्मणि आत्मशब्दप्रयोगः कृतः। एवञ्च गौणः आत्मा यः वर्तते अर्थात् सगुणं ब्रह्म इति यद् उच्यते तस्य अस्तित्वमेव तदानीं न आसीत्। अतः तत्र आत्मशब्दप्रयोगस्य दृष्टत्वात् आत्मा नाम तदानीं निर्गुणब्रह्म इत्येव अङ्गीकरणीयम् इति तदेव उच्यते। गौणश्चेत् न आत्मशब्दात् इति उक्तम्। गौणः ब्रह्म तत्र उच्यते जन्मादिसूत्रभाष्ये इत्यादिषु उच्यते इति चेत् न, किन्तु निर्गुणं ब्रह्म एव तत्र उच्यते, तत्रैव आत्मशब्दप्रयोगः दृश्यते इति अस्माभिः तत्र अनुमानं कर्तुं शक्यते इत्यर्थः। एवञ्च जन्माद्यस्यतः इत्यस्मिन् सूत्रे भाष्ये एतदपि अस्माभिः पूर्वमेव उक्तं। लक्षणावृत्तिद्वारा कदापि तस्य बोध्यत्वं न सिद्ध्यति इति तत्रैव अस्माभिः उक्तं। यतः वाच्यत्वेन दृष्टः असौ सत्त्वोपादिकः न भवेत्, कुतः आत्मशब्दात् इति तदेव उक्तम्। एवञ्च यः वाच्यो भवति अद्वैतमते किमुच्यते, ब्रह्मणः वाच्यत्वं नास्ति किन्तु लक्ष्यत्वं वर्तते इत्युच्यते। परन्तु यत्र यत्र लक्ष्यत्वं भवद्भिरङ्गीक्रियते तदपि वस्तु अन्येन येन केनापि शब्देन वाच्यं भवेदेव। यत् वाच्यं वस्तु न भवति, यद्वस्तु वाच्यं न भवति तद्वस्तु केनापि प्रकारेण लक्ष्यमपि भवितुं नार्हति। अतः आनन्दतीर्थीय भाष्ये तदु स्फुटतया उक्तं, सर्वशब्द अवाच्यस्य लक्षण अयुक्तेः इति। तदेव मया तद्दिने उक्तं। गङ्गायां घोषः इत्यत्र गङ्गाशब्दस्य तीरे लक्षणा क्रियते, तीरे लक्षणा क्रियते, गङ्गातीरे घोषः इत्यर्थः अस्माकम् उत्पद्यते। एवञ्च लक्ष्यार्थः कः, तटः, तीरम् अर्थात् तटः तत्र लक्ष्यार्थः। एवञ्च गङ्गाशब्देन गङ्गाशब्दस्य लक्ष्यत्वं तीरे, परन्तु यश्च तटः वर्तते स तु तटः गङ्गातटे घोषः, तटः गङ्गाशब्देन लक्ष्यभूतः, परन्तु तटशब्देन वाच्यः भवत्येव। यदि येन केनापि शब्देन तस्य वाच्यत्वं यदि न सिद्ध्यति तर्हि कथं वा केवलं लक्ष्यत्वं वक्तुं शक्यते? कदापि तथा न भवति। यत्र कुत्रापि लक्ष्यत्वम् अङ्गीकर्तुं शक्यते, परन्तु तत्पुनः यत् लक्ष्यम् इति अस्माकम् उपलभ्यते तद्लक्ष्यं पुनः तेन शब्देन वाच्यं भवत्येव
ತದ್ವದೇವ ಬ್ರಹ್ಮಣಃ ಲಕ್ಷ್ಯತ್ವಂ ಕೇವಲಂ ಇತಿ ಅಂಗೀಕರ್ತುಂ ನ ಶಕ್ಯತೆ ತದ್ ಅನ್ಯೇನ ಕೇನಾಪಿ ಶಬ್ದೇನ ವಾಚ್ಯಂ ಭವಿತುಮ್ ಅರ್ಹಮೇವ ಭವಿತುಮ್ ಅರ್ಹತ್ಯೇವ यदि वाच्यत्वं न सिद्ध्यते तर्हि लक्ष्यत्वमपि वक्तुं न शक्यते इति अस्माभिः सम्यक् प्रतिपादितम् अतः तस्मिन्नेव यत् ब्रह्म स्वीकृतं वर्तते पूर्वसूत्रेषु तस्मिन् ब्रह्मणि आत्मशब्दप्रयोगस्य दृष्टत्वात् आत्मा वा इदमग्रे आसीत् नान्यत् किञ्चनमिषत् स ईक्षत लोकान् सृजा इति ऐतरेके च सृष्टेः पूर्वस्य पुरुषस्य आत्मशब्देन अभिधानात् तस्य शब्दस्य पूर्णे ब्रह्मणि मुख्यवृत्तता प्रागभानि एवञ्च आत्मशब्देन यत् ब्रह्म प्रतिपादितं तस्मिन् ब्रह्मणि पूर्णे ब्रह्मणि मुख्यवृत्तता प्रागभानि मुख्यवृत्तत्वं नाम किं वाच्यत्वं तत्र वाच्यत्वं अस्माभिः प्रतिपादितं तदेव उच्यते वदन्ति तं तत्त्वविदस्तत्त्वं यज्ञानम् अद्वयं ब्रह्मेति परमात्मेति भगवानिति जप्यते दत्तं दुर्वासदं सोम आत्मेत ब्रह्मतं भवान् इति भागवते उक्तम् अपि च शुद्धे महाविभूताख्ये परे ब्रह्मणि शब्दते मैत्रेय भगवत्शब्दः सर्वकारणकारणे इति विष्णुपुराणेऽपि उक्तम् एवञ्च गौणस्य वाच्यत्वम् इति न वक्तव्यम् किन्तु पूर्णस्य शुद्धस्यैव वाच्यत्वम् अस्माभिः अङ्गीकृतं तदेव उपनिषदि अपि तदेव प्रतिपादितं वर्तते तदेव अत्र उक्तम् अत्र टीकायामपि तदेव उच्यते वदन्ति इति श्रीभागवते वदन्ति इत्यर्थः अद्वयम् इत्यस्य अर्थः कः एकम् इत्यर्थः शुद्ध इति श्रीवैष्णवे शुद्ध ब्रह्म इत्यपि श्रीवैष्णवभाष्येऽपि शुद्ध इत्युच्यते शब्दितुम् इत्यस्य शब्दगोचरतां नेतुम् इत्यर्थः शब्दबोध्यत्वम् इत्यर्थः अर्थात् तदेव शब्दितुम् अत्र इदानीम् अस्माभिः किम् उच्यते एवञ्च आत्मशब्दप्रयोगात् तत्र निर्गुणं ब्रह्म इति यदुच्यते तदेव अस्माभिः मुख्यं ब्रह्म इत्युच्यते तस्मिन् एव वाच्यत्वं वर्तते न पुनः अन्यत् ब्रह्म स्वीकृत्य तत्र वाच्यत्वं वर्तते उपनिषदैकगम्यत्वं तत्र वर्तते जिज्ञास्य ब्रह्मणि उपनिषदैकगम्यत्वं नास्ति इत्यादिकं न वक्तव्यम् इति उच्यते अस्माभिः एवञ्च तदेव उक्तं जन्माद्यस्य यतः इत्यस्मिन् सूत्रभाष्ये प्रथमतः एव अस्माभिः एतत् सर्वम् उक्तं लक्षणावृत्तिद्वारा ब्रह्मणः कदापि बोध्यत्वं न भवति तत्र भागवतशास्त्रे तदेतत् सर्वम् उक्तं भागवते किम् उक्तं तत् मुख्यं ब्रह्म स्वीकृत्यैव तत्र उक्तं भागवतेऽपि तदेव उक्तं वदन्ति तं तत्त्वविदस्तत्त्वं यज्ञानम् अद्वयं ब्रह्मेति परमात्मेति भगवानिति शब्दते इति यत् मुख्यं ब्रह्म वर्तते तत्स्वीकृत्य तत्रैव ब्रह्मेति परमात्मेति भगवानिति शब्दते तस्यैव ब्रह्म इति व्यवहारः वर्तते परमात्मा इति व्यवहारः वर्तते भगवान् इति शब्दप्रयोगः वर्तते एवञ्च शुद्धं ब्रह्म इति यदुच्यते तत्रैव आत्मशब्दप्रयोगः परमात्मा इति तद्ब्रह्म एव परमात्मा इति शब्देन उक्तम् एवञ्च तत्रैव वाच्यत्वं वर्तते शब्दवाच्यत्वं पुनः गौणब्रह्मणि शब्दवाच्यत्वं वर्तते इति वक्तुं न शक्यते ब्रह्मेति परमात्मेति भगवान् इति शब्दते अपि च पुनः अत्र तु पुनः सुस्पष्टमुक्तं शुद्धे महाविभूताख्ये परे ब्रह्मणि शब्दते इति लिखितम् अतः यत् शुद्धब्रह्म मुख्यं ब्रह्म इति यदुच्यते
तत्रैव शब्द्यते इत्यस्य अर्थः कः? तद् शब्दवाच्यं भवति इत्यर्थः। एवञ्च बहुषु पुराणेष्वपि एतादृशानि वाक्यानि अस्माकम् उपलभ्यते। एवञ्च स्मृतिद्वारा किमुक्तं? पूर्णं निरुपाधि निर्गुणं ब्रह्म इति यद्वर्तते तदेव शब्दवाच्यम् इति उक्तम्। एवञ्च ब्रह्म यदि अवाच्यं भवति तर्हि शब्दद्वारा तस्य व्यक्तत्वमेव न सिद्ध्यति इति अन्ते उक्तं। न हि अवाच्यः शब्दितुं शक्यः। यः अवाच्यो भवति तस्य पुनः लक्षणाव्यापारेणापि तस्य बोधनं न शक्यते। यत्र वाच्यत्वं वर्तते, येन केनापि शब्देन यद् वस्तु वाच्यं भवति तत्रैव लक्षणया बोध्यत्वम् अङ्गीक्रियते। यद् वाच्यमेव न भवति तत्र लक्षणाविषयत्वमपि न भवति इति अस्माभिः उक्तं। तदुच्यते। तदेव उक्तं पुनः भागवते अन्यत्रापि सप्तमस्कन्धे एवमुक्तम्। आत्मा नित्यो अव्ययः शुद्धः एकः क्षेत्रज्ञः आश्रयः अविक्रियः स्वदृग् हेतुः व्यापकः असंगी अनावृतः इत्यादि शब्दानां प्रयोगः तत्रैव उक्तं वर्तते। अर्थात् किं? सः आत्मा भवति, सः आत्मा नित्यः, सः अव्ययः शुद्धः वर्तते, एकः वर्तते। क्षेत्रं जानाति इति क्षेत्रज्ञः, सः क्षेत्रज्ञो भवति। आश्रयः सर्वेषां पदार्थानां स एव आश्रयो भवति। अविक्रियः विकाररहितः भवति। सः स्वदृग् हेतुः इति वर्तते। अर्थात् सः सर्वं द्रष्टुं शक्नोति, सर्वज्ञः आत्मदर्शी इत्यर्थः। अपि च हेतुः अर्थात् सर्वस्यापि अयं कारणं भवति इत्यर्थः। हेतुः व्यापकः सर्वत्र व्यापृतो वर्तते तद्ब्रह्म इत्युच्यते। अपि च असंगी अनावृतः सर्वत्र व्यापृतः परन्तु असंगो ह्ययं पुरुषः इति श्रुतिषु उक्तम्। अतः असंगत्वं तस्य वर्तते। अस्माकम् असंगत्वं नास्ति। सर्वपदार्थमध्ये यदा वयं भवामः तदानीं तत्तत्सम्बन्धः अस्मासु दृश्यते, परन्तु भगवान् असंगो ह्ययं पुरुषः। पद्मपत्रमिवाम्बसा इति यदा उच्यते तद्वदेव अयम् इदं ब्रह्म असंगं भवति। सम्बन्धः तत्र नास्ति। अतः अज्ञानादिसम्बन्धः ब्रह्मणि न भवति इत्यर्थः। अतः असंगः इत्युच्यते। अनन्तरम् अनावृतश्च सः आवरणरहितः सर्वत्रापि वर्तते। तस्य अस्माकं पुनः अज्ञानेन आवृतत्वं वर्तते जीवस्य। द्विविधम् अज्ञानं वर्तते, परमाच्छादिक जीवाच्छादिक इति अज्ञानद्वयं वर्तते अस्माकं पुनः। यः जीवः अन्तः वर्तते तस्य परमाच्छादिक इति वर्तते। अर्थात् जीवाच्छादिक परमाच्छादिक इति मायाद्वयेन अयं जीवः आवृतो वर्तते। अर्थात् जीवाच्छादिका काचित् माया वर्तते। अतः अस्माकं यत् स्वरूपं वर्तते, ज्ञानानन्द जीवस्य स्वरूपतः यत् ज्ञानानन्दरूपत्वं वर्तते तदस्माकं न ज्ञायते इदानीं। कुतः न ज्ञायते? जीवाच्छादिका माया इति काचित् माया वर्तते। तया मायया आवृतः अयं जीवः। अतः जीवस्य स्वरूपज्ञानं न जायते। अपि च अन्यया मायया अयमेव जीवः आच्छादितः। अनया किं भवति इति चेत् परमाच्छादिका माया। अतः जीवस्य पुनः
भगवद्विषयकज्ञानम् इदानीं न भवति। कुतः न भवति? परमाच्छादिकया मायया आवृतः। अतः भगवज्ञानमपि अस्माकं न भवति, परमाच्छादिका माया वर्तते, जीवाच्छादिकाया माया वर्तते, तया मायया आवृतोऽयं जीवः। अतः अस्माकम् अस्मज्ञानं स्वरूपज्ञानं यद्वर्तते तदपि इदानीम् अस्माकं न भवति इति तदेव उक्तम्। अतः तत्र आवृतः भवति कः? जीवः। परन्तु भगवान् कीदृशः? अनावृतः इति उक्तम्। भगवतः पुनः माया आवृतत्वं भगवतः नास्ति, केवलं जीवस्यैव अज्ञानावृतत्वं, न पुनः भगवतः अज्ञानावृतत्वं मायावृतत्वम् इत्यादिकं भगवतः नास्त्येव। अतएव भागवते असङ्गी अनावृतः इति उक्तम्। अतः सः तादृशः भवति आत्मा इति, स एव आत्मा इति उक्तम्। एवञ्च ओम तन्निष्ठस्य मोक्षोपदेशात्, ओम तन्निष्ठस्य मोक्षः उपदेशात् इति उक्तम्। अर्थात् यः शब्दवाच्यं यद् ब्रह्म वर्तते तद्ब्रह्मणः ज्ञानादेव अस्माकं मोक्षः भवति इति उक्तम्। अतः गौण आत्मनः अत्र स्वीकारः न भवति, तत्र मोक्षोपदेशः न कृतः। गौण आत्मज्ञानेन मोक्षः इति कुत्रापि नोक्तम्। अतः अत्र मुख्यं ब्रह्म यद्वर्तते तन्निष्ठस्य मोक्षोपदेशात्। एवञ्च तादृश ब्रह्मणः ज्ञानेनैव मोक्षः इति उपदेशः कृतः। अतः एतद् न भवति तन्निष्ठस्य मोक्षोपदेशात्। अत्र किं वर्तते? टीकायां किमपि न लिखितं, तावदेव टीकायां वर्तते। पेज नंबर 116। टीकायां तावदेव उक्तम्। अनन्तरम् ओम तन्निष्ठस्य मोक्षोपदेशात् ओम इति वर्तते। तन्निष्ठस्य मोक्षोपदेशात् तन्निष्ठस्य मोक्षः उपलभ्यते इति उक्तं। मोक्षोपदेशः कृतः तन्निष्ठस्य, अर्थात् निर्गुणं ब्रह्म इति यदुच्यते। निर्गुणं ब्रह्म नाम किं? मुख्यं ब्रह्म इति यदुच्यते। तत्र यः पुरुषः भक्तिं करोति तस्य पुरुषस्य मोक्षोपदेशात् मोक्षः उपलभ्यते इति उपदेशः शास्त्रेषु कृतः। अतः तन्निष्ठस्य मोक्षोपदेशात् शब्दवाच्यं ब्रह्म सगुणं ब्रह्म इति न वक्तव्यम्। मुख्यं ब्रह्म इति यद्वर्तते तदेव अत्र स्वीकरणीयम् इत्यर्थः। यद्यपि अस्माकं मते पुनः सगुणं ब्रह्म निर्गुणं ब्रह्म इति ब्रह्मणि द्वैविध्यं नास्त्येव। अस्मन्मते तदा नास्ति। अस्मन्मते अथातो ब्रह्मजिज्ञासा इत्यत्र ब्रह्मणः जिज्ञासा ब्रह्मजिज्ञासा। ब्रह्मशब्दवाच्यः कः? साक्षात् विष्णुरेव, श्रीकृष्णः एव ब्रह्मशब्दवाच्यः। सः निर्गुणं ब्रह्म वा सगुणं ब्रह्म इति तत्र विचारः एव न वर्तते। स एव मुख्यं ब्रह्म, विष्णुरेव मुख्यं ब्रह्म अस्माकं मते। अतः विष्णुः एव श्रीकृष्णः। श्रीकृष्णः सगुणं ब्रह्म,
अन्यत् निर्गुणः निराकारः अनित्य शुद्धः इति तथा नास्ति एव निर्गुणो भवति तद् ब्रह्म अर्थात् विष्णुः निर्गुणः इति अस्माभिरपि अङ्गीक्रियते परन्तु निर्गुणत्वं नाम किं सत्त्वगुण रजोगुण तमोगुण रहितः सः विष्णुः अतः निर्गुणः इत्युच्यते तावदेव न पुनः गुणानां धर्माणाम् अभावः यत्र वर्तते तत् ब्रह्म इति तैः यथा उच्यते तथा अस्माभिः नाङ्गीक्रियते अतः अस्माकं मते चिन्ता एव नास्ति परन्तु तैः तत्र द्वैविध्यं ब्रह्म विचारे द्वैविध्यम् अङ्गीकृतम् एवञ्च वाच्यत्वं कुत्र उपनिषत्तत्त्वसमन्वयात् इति उक्तम् उपनिषदैकगम्यत्वं ब्रह्मणः उक्तम् इत्युक्तं तदानीं तैः प्रश्नः कृतः नैव उपनिषदैकगम्यत्वम् इति वेदवेद्यत्वं वेदैश्च सर्वैरहमेव वेद्यः इत्यादिकं वर्तते अतः वेदवेद्यत्वं कस्य इत्युक्ते हे निर्गुणब्रह्मणः न सगुणब्रह्म इति अपरं ब्रह्म वर्तते तस्य वेदैकवेद्यत्वम् उपनिषदैकगम्यत्वं तत्सर्वं तत्र समन्वयति न निर्गुणब्रह्मणि इति तेषाम् आक्षेपः कृतः परन्तु अस्माकं मते कथम् इति चेत् तथा नास्ति एव तदेव उच्यते ओम तन्निष्ठस्य मोक्षोपदेशात् ओम तन्निष्ठस्य मोक्षः उपदिश्यते अर्थात् निर्गुणं ब्रह्म इति यदुच्यते तदेव विष्णुः अस्माकं मते एवञ्च एकान्तभक्ताः ये वर्तन्ते तेषां भक्तानां पुनः मोक्षोपदेशः कृतः भगवद्ज्ञानेन मोक्षः उपलभ्यते इति उक्तम् अतः तद्ब्रह्म कीदृशं शब्दवाच्यं भवति उपनिषदैकगम्यत्वं यत्र वर्तते उपनिषद्वेद्यत्वं वेदवेद्यत्वं यस्मिन् ब्रह्मणि वर्तते तद्ब्रह्मणः उपासनेन अर्थात् तत्र यदि भक्तिः क्रियते तर्हि तस्य पुरुषस्य मोक्षः इति श्रुतिषु उक्तम् अतः अन्यद् ब्रह्म इति न स्वीकरणीयम् इति तात्पर्यम् अत्र अतः सगुणब्रह्म निर्गुणब्रह्म इति मास्तु इति उच्यते गोविन्दभाष्ये उक्तं चतुर्षु न इत्यनुवर्तते तैत्तरीयके चतुर्षु च न तन्निष्ठस्य मोक्षोपदेशात् इति वर्तते अनन्तरं तत्र न इति निषेधार्थक शब्दः अत्र सूत्रे तन्निष्ठस्य मोक्षोपदेशात् इति वर्तते अत्र न शब्दः वर्तते वा न इति न निवर्तते वा अत्र न दृश्यते सूत्रे न दृश्यते किन्तु ईक्षतेर्ना शब्दम् ओम ओम ईक्षतेः अर्थात् पश्यति अतः ईक्षतेः न अशब्दम् अशब्दं न भवति ब्रह्म अवाच्यं न भवति इति तत्र न इति शब्दः वर्तते तादृश निषेधार्थक नकारस्य अत्र अनुवृत्तिः अस्माभिः चतुर्षु सूत्रेष्वपि तस्य अनुवृत्तिः भवति इति उक्तम् एवञ्च अस्मिन् सूत्रे न इति शब्दः न वर्तते ईक्षतेर्न शब्दम् इत्यस्मिन् सूत्रे न इति यत् पदं वर्तते तत्पुनः चतुर्षु सूत्रेष्वपि तस्य अनुकर्षणं क्रियते अतः पूर्वसूत्रस्थ नकारस्य अत्र पुनः अनुकर्षणम् एवञ्च ब्रह्म सगुणं न इत्यत्र न इति उक्तम् प्रमाणं किम् इत्यस्य इदानीम् एतदुच्यते इदानीं चतुर्षु सूत्रेषु न इत्यनुवर्तते तैत्तरीयके उक्तम् असद्वा इदमग्र आसीत् ततो वै सदजायत तदात्मानं स्वयमकुरत इत्यारभ्य यदा ह्येवैष एतस्मिन्न दृश्ये अनात्मे
अनिरुक्ते अनिलियने अभयं प्रतिष्ठां विन्दते अततो भयं गतो भवति यदा ह्येव एष एतस्मिन् उदरमन्तरं कुरुते अत तस्य भयं भवति इति तैत्तिरीयश्रुतौ एवमुक्तम् इति प्रपञ्चातीते वेदवाच्ये विश्वकर्तरि तस्मिन् परब्रह्मणि परिनिष्ठितस्य विमुक्तिकथनात् न स गौणः इति इदानीं गोविन्दभाष्ये तन्निष्ठस्य मोक्षोपदेशात् इति सूत्रस्य अर्थः अत्र विवृतो वर्तते। तस्य अर्थः कः इति चेत् तदेव उक्तम्। असद्वा तैत्तिरीयश्रुतौ एवं वर्तते। असद्वा इदमग्र आसीत् ततो वै सदजायत तदात्मानं स्वयमकुरुत इति इत्यारभ्य तस्मात् आरभ्य एतत् सर्वम् उक्तम्। तत्र उच्यते तस्य अर्थः कः इत्यपि अत्रैव उत्तरत्र टीकायां भाष्यस्य या टीका वर्तते तत्रापि लिखितं वर्तते। टीकायाम् असद्वा इति अस्य अर्थः कः इदं जगत् पुनः पुनः वक्तव्यं भवति अतः तदेव उच्यते असद्वा इदमग्र आसीत् इति वर्तते। असत्वा इदम् अग्र आसीत् इत्यत्र अग्र इति शब्दस्य वेदे अग्र इत्युच्यते अग्रे इत्यर्थः। इदम् असत्वा इदम् इदं जगत् अग्रे अर्थात् प्रलयकाले सृष्टेः प्राक् असत् आसीत् इति अन्वयः। असत् आसीत् इत्यस्य किम् अग्रे आसीत् इत्युच्यते असत् आसीत् इत्यस्य बाधः भवति परस्पर अन्वयं कर्तुं न शक्यते। इदं जगत् सृष्टेः प्राग् आसीत् इति उच्यते अत्र तज्जगत् असत् इति यदि कथ्यते असतः अस्तित्वं कथं भवति। अतः असत् अत्र वर्तते इति वाक्यप्रयोगः एव समीचीनतया न भवति। अत्र घटो वर्तते इति वक्तुं शक्यते कुतः घटः सन् सत्पदार्थः अतः अत्र घटो वर्तते इति वक्तुं शक्यते। अत्र शशिविषाणं वर्तते इति वक्तुं शक्यते वा शशिविषाणम् असत् तस्य अत्र वर्तते इति वक्तुं न शक्यते। अतः इदम् असद्वा इदमग्र आसीत् इत्यत्र जगत् इदं नाम जगत् अग्रे सृष्टे अग्रे नाम सृष्टे प्राक् असत् असदासीत् न वर्तते इति नार्थः। किन्तु अतः असत् शब्दस्य न सत् असत् इति नार्थः असत् शब्दस्य सूक्ष्मम् इत्यर्थः। अतः प्रलयकाले इदं जगत् सूक्ष्मम् इत्यर्थः असद्वा इदमग्र आसीत् इत्यत्र ब्रह्मैव आसीत् तस्मिन् विलीनमासीत् इत्यर्थः। तत्र तदानीं किम् आसीत् अग्रे सूक्ष्मम् आसीत् अर्थात् ब्रह्मैव आसीत् तदानीं तस्मिन् ब्रह्मणि इदं जगत् अत्यन्तं सूक्ष्मरूपेण आसीत् इति अत्र तात्पर्यम्। एवञ्च अस्माभिः आचार्यैः उक्तं तस्योदरस्थजगतः सदमन्दसान्द्र स्वानन्दतुष्टौ पुषोऽपि रमारमस्य भूत्यै निजाश्रितजनस्यै सृज्य सृष्टौ ईक्षा बभूव परनामनिमेषकान्ते इति भगवतः ब्रह्मणः आयुषः अनन्तरं यदा सृष्टिकालः भवति तदानीं विष्णुः किं करोति स्व उदरस्थान् जीवान् स्वीकृत्य सृष्टिं करोति। एवञ्च इदं जगत् अत्यन्तं सूक्ष्मरूपेण भगवतः विष्णोः उदरे एव आसीत्। एवञ्च इदं जगत् सूक्ष्मरूपेण आसीत्। तत्र कुत्र आसीत् ब्रह्मैव यद्यपि पूर्वमुक्तम् अस्माभिः
एको नारायण आसीत् न ब्रह्मा न शङ्करः इति अन्या च श्रुतिर्वर्तते। एवञ्च ये असद्वा इदमग्र आसीत् इदं जगत् सूक्ष्मरूपेण वर्तते इत्यपि उक्तं किल इति चेत् अतः व्यक्तरूपेण इदं जगत् नासीत्, किन्तु केवलं विष्णुः व्यक्तरूपेण तदानीं प्रलयकाले आसीत्। तत्रैव तस्य उदरे एव इदं जगत् सूक्ष्मरूपेण विलीनम् आसीत् इत्यर्थः। अनन्तरं ततो असतः सूक्ष्मात् ब्रह्मणः सत् स्थूलं जगदजायत। अविद्यमानस्य कदापि सृष्टिर्न भवति, विद्यमानस्यैव प्रकटनं केवलं, विद्यमानस्यैव पुनः अभिव्यक्तिः भवति। अविद्यमानस्य सृष्टिः इति कदापि न भवति। असत्सकाशात् किमपि न जायते। अतः असत् कुत्रापि पुनः असतः उत्पत्तिर्नास्ति। अतः जगतः असत् इत्यस्य इदं जगत् सूक्ष्मरूपेण आसीत्। भगवान् विष्णुः सृष्टिं विधातुम् इच्छां चकार। अनन्तरं किं सूक्ष्मरूपेण तस्य उदरे एव स्थितस्य प्रपञ्चस्य स्थूलतापादनम् एव सृष्टिः इत्यर्थः। तदेव उक्तं ततो असतः सदजायत इति वर्तते। अर्थात् ब्रह्मणः सत् स्थूलं जगत् अजायत इत्यर्थः। तद्ब्रह्मैव स्वयमात्मानमकुरुत इति वर्तते। सूक्ष्मं चिदचित् शक्त्युपेतं स्वं स्थूलं चिच्छक्त्युपेतं सत् जगत् जगद्रूपम् अरचयत् इति अर्थः। स्वं तदेव उक्तं तत् तद्ब्रह्मैव स्वयं आत्मानम् अकुरत। तद्ब्रह्मैव सूक्ष्म ब्रह्म स्थूल सूक्ष्म ब्रह्मणः सकाशात् स्थूल जगतः अभिव्यक्तिः इत्यर्थः। एवञ्च चित् अचित् इति शक्तिभ्यां युक्तं भवति तद्ब्रह्म। तादृशं ब्रह्म अर्थात् हरिः विष्णुः स्वयं अर्थात् अन्यस्य सहायं विना स्वयमेव सः चिच्छक्तियुक्त चिच्छक्तियुक्तं स्थूलं जगत् रचयामास इत्यर्थः। चैतन्यशक्तियुक्तं स्थूलं जगत् सः रचयामास इत्यर्थः। चित्शक्तिः इत्यस्य अर्थः कः? ज्ञानम् इत्यर्थः। अर्थात् ज्ञानरूप धर्मः तत्र वर्तते इत्यर्थः। तस्य विकासः अर्थात् तस्य स्थूलत्वं एवं अचित् वर्तते। अचित् नाम किं? जडात्मकं महत्तत्वादिकं वर्तते। तत्र महत्तत्वादिरूपेण तस्य पुनः सृष्टिः इत्यर्थः। एतत् सर्वं तस्य सृष्टिप्रकारः कथं भवति इत्येतदेव अत्र उच्यते। तदेव अत्र स्पष्टं लिखितं। तद्ब्रह्मैव स्वयम् आत्मानम् अकुरत। अर्थात् सूक्ष्मं चिदचित् शक्त्युपेतं स्वं चित् अचित् शक्त्युपेतं किं? स्वं स्वयं विष्णुः स्वं स्थूलं चिच्छक्त्युपेतं सत् जगद्रूपम् अरचयत। तत् पुनः चिच्छक्त्युपेतत्वम् अर्थात् चैतन्यं तत्र जीवस्य तथा जीवस्य यद्यपि जीवाः नित्याः, तस्य उदरे
जीवाः तत्रैव तदानीं प्रलयकालेपि जीवाः आसन् एवञ्च ज्ञानशक्त्या संयुतान् अकरोत् सः जीवान् इत्यर्थः तत्र हरे नमः पुनः श्वः ब्रूमः